हरिः ॐ। श्रियकान्ताय कल्याण निधये निधयेऽर्थिनां श्रीवेङ्कट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेद विदे विखनसे नमः। यस्य द्विरद वक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये। श्री गोविंद गोविंद गोविंद। अथ भगवतः महापुरुषस्य श्री महाविष्णुः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे श्री श्वेतवराह कल्पे वैवस्वतमन्वे कलियुगे प्रथमपादे जम्बूद्वीपे भारते भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराह क्षेत्रे श्री वेङ्कटाचले श्री श्रीनिवास दिव्य सन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभ अस्य देवदेवस्य भगवतः नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रीशेषाचल निवासिनः श्रीभूमि नीला समेत श्री श्रीनिवासस्वामिनः प्रीत्यर्थं श्री श्रीनिवासस्वामी కైంకర్య అసే యజమానస్య గోత్రోద్భవస్య. అందరూ మీ మీ గోత్రాలను స్మరించుకోవాల్సింది, మీ యొక్క జన్మ నక్షత్రము, జన్మరాశి స్మరించుకోవాల్సింది, మీ నామధేయము, మీ ధర్మపత్ని నామధేయము, మీ కుటుంబ సభ్యుల నామధేయములన్నీ స్మరించుకుని మీ మీ ప్రార్థనలు అన్య స్వామి వించుకుని ప్రార్థన చేసుకోవాల్సి ఉంది. సహ కుటుంబానాం సహ బాంధవానాం సహ పరివారాణం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి సంపూర్ణ కృపాకటాక్ష వీక్షణ ఫలసిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య అనుకూల సిద్ధ్యర్థం సర్వలోకక్షేత్రం శ్రీభూమి నీలా సమేత శ్రీ శ్రీనివాస స్వామినః। కళ్యాణ వైవాహిక మహోత్సవాంగం శ్రీ వైఖానస దివ్య ఆగమ భగవచ్చాస్త్ర ఆచార్య ముఖేన అహం కారయిష్యే సర్వం శ్రీ శ్రీనివాస స్వామి అర్పితమస్తు. भगवान श्री वेंकटेश्वर स्वामी बालाजी परब्रह्म महाविष्णु के अवतार तिरुमला के पावन पर्वत पर भक्त कोटि को दर्शनों से अनुग्रहित कर रहे हैं। वत्सांकम पुंडरीकायता शंखम चक्रम धाराय संतम कराभ्याम दातारमतम पाणिना वैवराणाम अन्येनांकम बिभ्रतम भ्राजमानम। श्री वत्सांकित भगवान श्री श्रीनिवास शंख एवं चक्र के साथ अपने में महालक्ष्मी को स्थापित किए हुए तिरुमला में दर्शन दे रहे हैं। तिरुमला में पूजित होते हुए कलयुग के अवतार श्री वेंकटेश्वर स्वामी का आलय आनंद निलयम है, जो कि विश्व प्रसिद्ध पुण्य क्षेत्र है, सिद्धि क्षेत्र है, साधना क्षेत्र है। भगवान की यह असीम अनुकंपा ही है कि हम उनका दर्शन भूलोक में इस कलयुग के भयावह बंधनों मध्य कर पा रहे हैं। श्रीनयनोत्पलस्य शशिनं शेषाचलाधीश्वरं ब्रह्माद्यर्चितपादपद्मयुगलं लोकैकनेत्रोत्सवं वासिष्ठकादिभिर्मुनिगणे संस्तूयमानं सदा भक्तानाम् अखिलार्धताय नमः श्रीवेङ्कटेशं गुरुं। निरुपमगुणसिन्धुर्नित्यलक्ष्मी समेतो निखिलनिगमवेद्यो निस्तुलो वेङ्कटेशः निजचरणसमर्चासक्त भक्तौ गरक्षी निवसतु हृदये मे स्वाङ्घ्रिभक्तिं वितन्वन्। श्रीलक्ष्मीवल्लभारम्भां विखनो मुनिमध्याचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। नारायणं सकबलं सकलामरेन्द्रं वैखानसं मम गुरुं निगमागमेन्द्रं भृगुमरीचत्रिकश्यपमुखान् मुनीन्द्रान् सर्वान् कुलगुरून् प्रणमामि मूर्ध्ना। यस्य द्विरदवक्त्राद्यः पारिषद्यः परशितं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं बलं तदेव पते तेऽङ्घ्रिगुं स्मरामि। श्रीविष्णुं श्रीमहीयुक्तं शान्तं शेषं खगाधिपं सुदर्शनाद्यायुधानि समस्तानि नमाम्यहं। श्रिया समेत श्री परमहंस स्वरूपिणे श्रीमते नारायणाय नमः। श्री श्रीनिवास गुरवे महते नमोऽस्तु। एवं गुरु परम्परां ध्यात्वा प्रायम्या। ओम भूः श्री गोविंद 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 महाविष्णोराज्ञा प्रवर्तमानस्य स देवदेवस्य भगवतः नारायणस्य पुरुषोत्तमस्य त्रिमतिकिलाण्डकोटि ब्रह्माण्ड नायकस्य श्री शेषाचल निवासिनः श्री भूमि नीला समेत श्री श्रीनिवास स्वामिनः प्रीत्यर्थं सर्वलोकहितार्थं करिष्यमाणः वैवाहिक महोत्सव कर्मणि सद्योऽङ्कुरार्पण प्रतिसरबन्ध देवताराधना आघार कर्म माङ्गल्याराधना धारणा प्रधान लाज पूर्णाहुति होमादि आचरित सर्वकर्मसु सर्व उपकरण शुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थं सर्वत्र प्रोक्तं शुद्धि पुण्यः वचनं करिष्ये। आदौ कलशाराधनं करिष्ये। धारासु सप्त सुजमानशेषु सरस्तरिस्तु परिपूरितेषु अपोभिगृह्णन् प्रतिपादिष्ये। गृणामि दत्ताकुं सुचरकुं सुशर्मा इदमापश्यवा शान्ता शान्ततमा शुभा शुभतमा पूता पुततमा पुण्यः पुण्यतमा मेध्या मे अमृता अमृतसाः पूता ब्रह्म पवित्रेण पूता सूर्यभिः पुष्पादिभिः सर्वतीर्थतलमभ्यर्च सर्वतीर्थतलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्भवं शुद्धं सर्वमङ्गलदायिन ब्रह्मणा संवृतं यच्च मन्त्रपूतं शुभवहं। कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याताः पञ्चगङ्गाः प्रकीर्तिताः। ॐ एते शतं वरुणगे सहस्रं यज्ञियाः पाशा वितताः पुत्रा तेभ्यो न इन्द्रः सवितोत विष्णुर्विश्वे देवा मुञ्चन्तु मरुतस्वस्त्या। करके पाञ्चभौतिकमावाहयामि। जले सर्वतीर्थनमावहमि मुखे विष्णुं मध्ये रुद्रं मूले ब्रह्माणम् आवाहयामि कुम्भे ॐ भूः वरुणमावाहमि ॐ भुवः प्रचेतसमावाहमि ॐ सुवः रक्ताम्बरधरमावाहमि ॐ भूर्भुवस्वः यातस्पतिमावाहमि गङ्गाति सर्वतीर्थलाघ्मासं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुण्यपुष्पैः धूपदीपादि सर्वोपचारणार्थम् अक्षतं समर्पयामि गुडोपहरनिवेदं समर्पयामि पानीयं समर्पयामि सदक्षराकं ताम्बूलं समर्पयामि गङ्गादि सर्वतीर्थजलाय नमः सुप्रीतः सुप्रसन्न वरतो भवतो निर्विघ्नेन परिसमाप्त्यर्थं विश्वक्सेनाराधनं कृष्य विश्वक्सेनं सकल विबुध प्रौढ सैन्यादिनादं चक्रे करतलिगे शङ्खदण्डौ दधारणं मेघश्यामं सुपरिमकुटं पीतवस्त्रं शुभाङ्गं ध्याये दिवं विजितधनुजं सूत्रवत्या समेतम् ॐ आग्नेयस्माद्विजामहे त्वा विश्वे सदा त्वमहितो सुहुत निदत्तां प्रेक्षामती विबुधानामनादिः यामे शस्तां धनितां ददातु पद्माकारमण्डले ॐ भूः विश्वक्सेन समावाहमि ॐ भुवः शान्तमावाहमि ॐ सुवः हरमावाहमि ॐ भूर्भुवस्वः अमितमावाहमि ॐ नित्य अनपायनमावाहमि तद्दक्षिणे सूत्रवतीं वामे जयाम् आवाहमि सूत्रवती च समितां त्रिविश्वक्सेन स इदमासनं पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि पुण्यपुष्पैः पूजयामि धूपदीप सर्वोपचारार्थम् अक्षतं समर्पयामि गुडोपहार निवेदनं समर्पयामि पानीयं समर्पयामि सदक्षराकं ताम्बूलं समर्पयामि सुरासुर शिरोरत्नमरेचे खचिताग्रे विघ्नान्धकार सूर्याय विश्वक्सेन नमः सूत्रपति च विश्वक्सेन नमः सुप्रीतः सुप्रसन्न वरतो भवतो भवद्भिरनुज्ञातः सुपुण्यहं वाचयिष्ये वाच्यतां सुपुण्यहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु अस्तु प्रजाभिः प्रियतां प्रियतां प्रजाभिः शाम्यन्तु घोराणि घोराणि शाम्यन्तु शाम्यन्तु पाप्यन्तु शाम्यन्तु एतः एतः शाम्यन्तु शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेता निदते पदं समूढमस्य पाकुं श्रे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णो कर्माणि पश्यति यतो व्रतानि पस्पसे इन्द्रस्य युज्यसखा तद्विष्णो परमं पदकं सदा पश्यन्ति शूरयः देवे वचक्षुराततं तद्विप्रासो विपण्यवो जागृवाग्ं सस्यमिन्धते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदा सनरस्य बृंशत् द्रविणोदा वीरवते विषण्णो द्रविणो धारासते दीर्घमायुः सविता पश्चात्ता सविता पुरस्ता सवितोत्तरात्ता सविता धरात्तात् सविता नः सुवतु सर्वतातिं सवितानुरसतां दीर्घमायुः नवो नवो भवति जायमानोऽह्नां केतुरुषसा मेत्यग्रे भागं देवेभ्यो विददात्यायन् प्रचन्द्रदीर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्कुर्देतोपविशं यदा वै सूर्यवतेते अत नक्षत्रते सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वेत यत्कार्य स्यात् पुण्यः एव श्री श्रीनिवास स्वामिनः प्रीत्यर्थं सर्वलोकहितार्थं करिष्यमाणः वैवाहिक महोत्सवकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रन्तो वैवाहिक महोत्सवकर्मणि सर्वत्र प्रोक्षणार्थम् ॐ पुण्याहम् ॐ स्वस्तिरिन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु श्री श्रीनिवास स्वामिनः प्रीत्यर्थं सर्वलोकहितार्थं करिष्यमाणः वैवाहिक सर्वत्र प्रोक्षणार्थं पुण्याहं स्वस्तिं भवन्तो भवन्तो वैवाहिक महोत्सवकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं ओगं स्वस्ति रुद्ध्यास्महव्येर्नमसोपसभ्य मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवम शरदः त्रीणि त्रिणिवे देवानां वृद्धानि त्रीणि छन्दागुं ते त्रीणि सवनानि त्रयमे लोकः रुद्ध्यामेव तद्वीर्य एषु लोकेषु प्रतिष्ठते श्री श्रीनिवासस्वामी प्रीत्यर्थं सर्वलोकहितार्थं करिष्यमाणः वैवाहिक महोत्सवकर्मणि सर्वत्र प्रोक्षणार्थं पुण्यहं हृद्यं भवन्तो भवन्तो वैवाहिक सर्वत्र प्रोक्षणार्थं पुण्यहं ॐ रुद्यतां वृद्धिः समृद्धिः पुण्यहं समृद्धिः आपोहिष्ठां यो भवस्तानवोर्ज ददातना महिरणा यचक्षसे यो वश्यवतमोर्स तस्य भाजेते अणः। उशतीर्व मातरः तस्मारङ्गमामवः यस्य क्षयजन्वद आपो जनिदाचनः दिवि श्रेयस्त्वान्तरिक्षे तस्त्वपृथिव्या सम्भव ब्रह्म ब्रह्म चायत्वा पौमान सुवर्जनः पवित्रेण चर्षणिः यः पोतास पुनातु मा पुनन्तु मा देवजनाः पुनन्तमनवोध्या पुनन्तु विश्व आयवः जातवेदः पवित्रवतो पवित्रेण पुनाहिमा शुक्रेण देवदेततो अग्ने कृत्वा कृतो गुम्रणो यत्ते पवित्रमर्चिषि अग्निविततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्य अन्त्यवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागादो यस्ते बह्विस्तन्वो वीतपृष्ठः तया मतन्त तमाद्येषु वैगस्यमपतयोरैनां वैश्वनरश्मिभिर्मा पुनातो वातः प्राणेन शिरोमयो भुः द्यावा पृथिवे पयसापयोभिः ऋतावरे यज्ञे मा पुनीताम् सवितस्तृभिः वरशिष्ठैर्देवमण्वभिः अग्ने दक्षै पुनाहिमा येन देवा अपुनता येनापो दिव्यं कशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म प्रणीमहे यः पावमाने रध्येते ऋषिभिः सम्भृतगुं रसं सर्वगुं सपूतमश्नाते स्वदितं मातरिश्वना पावमानेर्यो अध्येते ऋषिभिः सम्भृतगुं रसं तस्मै सरस्वते द्वे क्षीरं सर्पिर्मदूदकं पावमाने स्वस्तयिनीः सुतुघाहे पयस्वतेः ऋषिभिः सम्भृतो रसः ब्राह्मणेषु मृतकं हितं पावमाने दशन्तु नः इमं लोकमतो अमं कामा समर्थयन्तु नः देवेर्देवे समाभृताः पावमाने स्वस्तयिनीः सुतुघाहे घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेषु मृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रस्सु नीति सहमापुनातो सोमस्वस्त्या वरणसमीच्या यमो राजा प्रमृणपुनात्मा जातवेदा मूर्जयन्त्या पुनातो तच्छं योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुवेशं षण्णो अस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। ॐ प्राच्या दिशि देवा ऋतुजो मार्जयन्तां दक्षिणायां दिशि मासा पितरो मां प्रतीच्यां दिशि गुहा पशवो मार्जयन्तां उदीच्यां दिश्यापपोषदयो वनस्पतयो मार्जयन्तामूर्ध्वायां दिशेघ्नः संवत्सरो यज्ञवतिर्मार्जयन्ताम् अतो धराधरेः नागेभ्यो मार्जयन्ताम्। ॐ वास्तोष्पते प्रतिजाने अस्मास्त्वा देशो अनमेवो भवानः यत्ते मे नो जुषस्व शन्नयेति द्विपदे चतुष्पदे वास्तोष्पते सग्मया सगं सदा ते सक्षिमहिरण्मयगातुमत्या आवह क्षमतयो ये वरुणो यूयं पात स्वस्तिभिः सदा नः अमीवः वास्तोष्पते विश्वारूपाण्यविषण्णं सखासु सेवये दिनः अनोरणीयान् महतो महीयान् आत्मा गुहातोऽस्य जन्तोः तमक्रतुं पश्यत वीतशोको धातु प्रसादान् महेशम्। विश्वक्सेनाय नमः वरुणाय नमः पुनः आचमनीयं समर्पयामि सुप्रीतः सुप्रसन्नवरतो भवतु यदास्थानमिदासुं प्रवेशयामि उत्सवार्थं क्षेमार्थं प्रदागमनाय च। श्री वेंकटेश्वर स्वामी के इस परम पवित्र कल्याणोत्सव में यानी कि उनके विवाहोत्सव में जो कि माता एवं माता भूदेवी के साथ वैखानस आगमोक्त पद्धति के अनुसार संपन्न किया जा रहा है। अभी अग्र पूज्य श्री विश्वक्सेन महाराज की पूजा की गई है। भगवान विश्वक्सेन महाराज श्री वेंकटेश्वर स्वामी के सर्वसेनाध्यक्ष हैं। भगवान ने उन्हें निरीक्षण एवं सुरक्षा का दायित्व सौंपा है। इसीलिए हर उत्सव में, भगवान के हर उत्सव में श्री विश्वक्सेन महाराज की प्रथम पूजा की जाती है, चाहे ब्रह्मोत्सव हो चाहे अन्य उत्सव हो। ब्रह्मोत्सवों में भी सर्वप्रथम भगवान श्री विश्वक्सेन की शोभा यात्रा ही निकाली जाती है। इससे वे वहाँ उस परिसर का निरीक्षण करते हैं और सुरक्षा प्रदान करते हैं। भगवान विश्वक्सेन महाराज की पूजा के साथ ही श्री वरुण देव की भी अभ्यर्थना की गई और उस रजत पात्र में समस्त पवित्र नदियों के जल का आह्वान भी किया गया। उसी जल से भगवान की सेवा की जा रही है। ये देखिए, नौ धान्यों के अंकुरण के लिए उन्हें मिट्टी के पात्रों में रखकर जल सिंचित किया जा रहा है और तुलसी पत्र, पुष्प, तांबूल इत्यादि से उसे आच्छादित करके यथाविधि उसे अंकुरण के लिए रखा जा रहा है। इसे ही अंकुरार्पण कहा जाता है। अक्षत डाले गए। यह अंकुरार्पण उत्सव का प्रारंभिक कैंकर्य है। सर्वप्रथम अंकुरार्पण ही किया जाता है। अंकुरार्पण से ही आने वाले समय का भी निर्धारण किया जाता है। अंकुरण यदि अच्छे से होता है तो आने वाला समय अच्छा होगा, समस्याएं हैं तो समस्याएं होंगी। और यह अति अनिवार्य प्रक्रिया है अंकुरार्पण। अंकुरार्पण के बिना उत्सव दैवी नहीं रह जाता, वह प्रेताविष्ट हो सकता है। इसलिए अंकुरार्पण अति अनिवार्य अंश है किसी भी उत्सव का। इस प्रकार से यह महत्वपूर्ण प्रक्रिया संपन्न की गई। अब रक्षाबंधनम का कार्य। समर्पयन्त्य दीर्घो हि जनर्विभुदापि राजन् तं मयि दोषायस्य ननाग्नो विपनार्पतन्तो। ॐ भूः शेषमावाहयामि, ॐ भुवः सहस्रशीर्षमावाहमि, ॐ सुवः नागराजमावाहमि, ॐ भूर्भुवस्व अनन्तमावाहमि। शेषस्य इदमासनं पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनं समर्पयामि, पुण्य पुष्पैः पूजयामि, धूपदीपादि सर्व उपचारणार्थम् अक्षतं समर्पयामि, गुडोपहार निवेदनं समर्पयामि, पानीयं समर्पयामि, सदक्षिणाकं ताम्बूलं समर्पयामि। शेषाय सुप्रीतः सुप्रसन्न वरदो भवतु। ॐ स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यतीतनर्वणाः स्वस्ति पूषा असुरो ददातु नः स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वा उपब्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिर्वागस्तये स्वस्तय आदित्यासो भवन्तु नः। विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निस्वस्तये देवानावन्तृभवः स्वस्तये स्वस्ति नो रुद्रपात्वम् असः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवती स्वस्ति इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कुधे स्वस्ति पन्था मनोचरिम सूर्या चन्द्रमसा आदिवां पुनर्ददता ज्ञाता जनता संगामे महीं स्वस्तयन्तारक्षवरिष्ठने महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रासखं समत्सु बृहद्य शोणावामिवारूहेम हं हो माङ्गिरा सङ्गयं च स्वस्त्यात्रेयं मनसा च तार्क्षं प्रयातपानिःशरणं प्रपद्ये स्वस्ति सम्भाते स्वभायन्नो अस्तु। ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगुं शुभम्। ओम नमो वेंकटेशाय। अब रक्षाबंधनम का पवित्र कार्य संपन्न किया जाएगा अर्चक स्वामियों द्वारा। रक्षाबंधनम यह पवित्र हल्दी लगा सूत्र है जो भगवान के दाहिने हाथ में बांधा जाएगा। भगवान वर के रूप में हमें दर्शन दे रहे हैं। प्रणाम करें भगवान को, उनके सुमधुर स्वरूप को हृदयंगम करें और अपने जीवन के सर्वाधिक महत्वपूर्ण एवं एकमेय इस पवित्र दर्शन को अपने पूर्ण भक्ति, श्रद्धा, आस्था, विश्वास के साथ करें, जिससे भगवान ने इस कलयुग में श्री वेंकटेश्वर स्वामी ने अपने दर्शन को ही अहोभाग्य का दर्जा दिलवा दिया है। हम केवल श्रद्धा के साथ उनके दर्शन ही कर लें और गोविंदा गोविंदा का जाप करें, उनके नाम का स्मरण करें, तो हमारा कल्याण हो जाएगा। भगवान ने यह छूट दे रखी है और इस प्रकार से भगवान हम सब पर असीम कृपा कर रहे हैं। यह जो कल्याणोत्सव है, यह भगवान का विवाहोत्सव है। इसमें हमें सदा ही अत्यंत पुण्य की प्राप्ति होती है। इसलिए इस पवित्र अवसर का लाभ ले लें, भगवान के चरणों में अपना ध्यान केंद्रित करें। भगवान ने केवल दर्शन एवं उनके नाम के मध्य ही हमें तर जाने हेतु आशीष वचन दिए हैं। इस कलयुग में भगवान स्वयं प्रकटित हुए हैं तिरुमला के पावन पर्वत पर। भगवान का यह सौंदर्य, उनका स्नेहमय आशीष देने वाला रूप हम सबको आह्लादित कर रहा है। आइए, हम सब पूर्ण भक्ति, श्रद्धा, विश्वास के साथ भगवान के इस करुणामय स्वरूप को, मंगलमय स्वरूप को अपने हृदय में स्थापित करें। ये रक्षाबंधनम का पवित्र सूत्र भगवान को एक वर के रूप में बांधा जा रहा है उनके दाहिने हाथ में। भगवान सदा ही कृपालु रहते हैं हमारे पर। केवल उनकी अपेक्षा है कि हम पूर्ण भक्ति के समर्पित भाव से उनका स्मरण करते रहें। ये जो मूर्ति आप देख रहे हैं, इसे मलयप्पा स्वामी कहा जाता है। यह भगवान श्री वेंकटेश्वर स्वामी की उत्सव मूर्ति है। मलयप्पा कोन नामक तमिलनाडु के स्थान पर यह प्रकट हुई थी स्वयं व्यक्त रूप से। उसे अर्चक स्वामियों ने प्राप्त किया भगवान के आदेश पर, अन्वेषण करके उसे ला करके यहाँ पर उत्सव मूर्ति के रूप में प्रतिष्ठित किया गया और उसकी पूजा की जा रही है। प्रत्येक उत्सव में, ब्रह्मोत्सव में भी भगवान श्री मलयप्पा स्वामी ही दर्शन देते हैं अपनी दोनों देवियों के साथ। यह अत्यंत ही महिमामय एवं हृदय को आनंदित कर देने वाला दृश्य। भगवान स्वयं ही उनका स्वरूप, उनका मंगलमय यह दिव्य स्वरूप हमारे सारे पापों को नष्ट कर देता है। 21 पीढ़ियों का इसमें हो सकता है, यह हमारे भक्तों की मान्यता है। हमसे पहले की 10 पीढ़ियां और आने वाली पीढ़ियां तथा वर्तमान में हम जिस पीढ़ी में हैं, उसे प्रकार से 21 पीढ़ियों का कल्याण हो जाएगा, केवल इस एक घंटे के पवित्र कल्याणोत्सव का दर्शन हम यदि पूर्ण भक्ति, श्रद्धा, आस्था के साथ करें तो। ये रक्षाबंधनम माता श्रीदेवी को बाएं हाथ में बांधा जाएगा। वे वधु हैं, प्रथम वधु। द्वितीय वधु माता भूदेवी हैं, उनके भी हाथ में यह रक्षाबंधनम बांधा जाएगा। भार्गव गोत्र में उत्तर फाल्गुन नक्षत्र के कन्या राशि में प्रकटित माता श्रीदेवी को प्रणाम किया अर्चक स्वामी ने। अब द्वितीय रक्षाबंधनम माता भूदेवी को, कश्यप गोत्र में रेवती नक्षत्र के मीन लग्न में प्रकटित माता भूदेवी के बाएं हाथ में यह रक्षाबंधनम। दोनों वधुओं को, माताओं को, जगन माताओं को, ममत्व से भरी हुई ममतामयी माताओं को ये रक्षाबंधनम बांधे गए। उनके चरणों में प्रणाम किया अर्चक स्वामी ने। अब भगवान के समीप जाकर के अब अर्चक स्वामी को भी रक्षाबंधनम बांधा जाएगा। जिससे कि वे इस परम पवित्र कल्याण को अबाध संपन्न कर सकें। भगवान का विवाह करवाने का सौभाग्य अर्चक स्वामी को प्राप्त है। यह अत्यंत ही पुण्यप्रद सौभाग्य है अर्चक स्वामी का। उनके माध्यम से हम सब इस कल्याणोत्सव को करवा रहे हैं। अर्चक स्वामी अपने स्थान पर आते हुए और अब भगवान अग्निदेव को प्रकट करके, उन्हें साक्षी बना करके आगे का कर्मणि आघार कर्म कृषे एतोर्विन्त्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धेरुक्तेर्वा वृद्ध्वांशं शुद्धाशेर्वान् ममत्तो इन्द्र शुद्धोन् आगे शुद्ध शुद्धाभिरूतिभिः शुद्धोर्घ्यं निधार्या शुद्धो ममध्ये सौम्यः इन्द्र शुद्धो हिनोर्यं शुद्धो रत्नानि दाशे कुण्डे सोम आवाहमि मयि देवात् मयि आशयस्तु मयि देवहूति देव्या होतारा तनुवा सुवीराः मह्यं यन्तु मम या नव्या आगुजमन सौम्यस्तु ये नो मानि आं कथमच्चां विश्वे देवासो अधिवोचतामि देवेशरुर्वे ऋणति विश्वे देवास हे वीरयध्वम् अग्निर्मन्युं प्रतिनुतन् पुरस्ताद्वा गोपा परिपाहिनस्त्वं बर्हिषु सप्तऋषीन् आवाहमि उद्धन्यमानमस्य अमेद्योपापनिचमानस्यन्तो खनन पितॄन् आवाहमि रेखायं स्कन्धमावाहमि रेखा गायत्र्या प्रोक्षान् जातवेत्रं गृहीत्वा घृतप्रतीति प्रज्वाल्य उपावरोहित अग्निधाय उपावरोह जातवेद पुनस्त्वं देवेभ्यो हव्यं वहन प्रजानन् आयुः प्रजां ह्रीमस्मासु अग्नि सदा पुष्पाक्षतान् क्षपेत् अग्न आयाह वितके गृणाणो हव्यताते नोता सत्यवर्गिषे अतिथेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देव सवित प्रसुव तत्सवितर्वरेण्यं वर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विषमतस्रुचो वेनावः स बुद्ध्या उपमा अस्य विष्टा सतश्च योनिमसतश्च वः। ॐ भूः ब्रह्माणमावाहमि ॐ भुवः प्रजापतिमावाहमि ॐ सुवः पितामहमावाहमि ॐ भूर्भुवस्त्वर्हिरण्यगर्भमावाहमि ब्रह्मणे नमः। इदमासनं सोमो दीर्घं सोमावाहमि यज्ञाङ्गमावाहमि सोम सोम अर्वन् सोम वीर्मखर्मणिं ददौ साधन्यं पितर्दिगं स देगं पितुस्त्रवणं यो ददासु तस्मै। ॐ भूः सोमावाहमि ॐ भुवर यज्ञाङ्गमावाहमि ॐ सुवरिन्दुमावाहमि ॐ भूर्भुवश्चन्द्रमावाहमि सोमस्य इदमासनं ब्रह्मणे नमः। अर्घ्यमाचमनं पुष्पं गुडोपहारं पानीं सदक्षां ताम्बूलमिति सर्वोपचारान् समर्पयामि। सोमाय महापाद्यमर्घ्यमाचमनं पुष्पं गुडोपहारं पानीं सदक्षां ताम्बूलमिति सर्वोपचारान् समर्पयामि। ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवता बद्धयत्वं नाकस्य पृष्ठे यजमानोस्त्वं सप्तर्षीणागुं सुकृतां यत्र लोकस्तत्रैवं यज्ञं यजमानं च देहि। ॐ प्रोक्ष कुरुष्टो अस्या खरेष्टो अग्ने त्वा स्वः वेदिरसे बर्हिषे त्वा स्वः बर्हिसृभ्यस्त्वा स्वः दिवे त्वा अन्तरिक्षाय त्वा पृथिव्यै त्वा पोषय त्वां त्वा पितृभ्यः ऊर्ध्वव्रजत्य ऊर्ध्वां पृथिवीं गच्छत उभाभ्यां प्रहरेम वेते पूषाते कृन्तिं विशतो आदित्यं व्यञ्जवसे मृतस्वसस्तं देवेभ्यः विष्णोस्तूपस प्राच्यां विष्णोस्तूपोसे गच्छन्तो विष्णोस्तूपोसे उत्तरवदेचर विष्णोस्तूपोसे पश्चिमसौदत्तां देवेभ्यो विष्णोस्तूपोसे मावहमि महाविष्णुमावहमि सदा विष्णुमावहमि व्यापी नारायणमावहमि श्रुतासे घृतासे ध्रुवासे तरुणासे वानस्पत्येव सुन्दस्व ब्रह्मन् प्रोक्षिष्यामि सोमन् प्रोक्षिष्यामि पात्रयोः ब्रह्माणम् आवाहमि सोम आवाहमि ब्रह्मण् प्रणेश यजमानवाचमच सोमापः प्रणेश यजमानवाचमच प्रणयग्निदेवता वर्धयत्वं नाकस्य यजमानत्वं सप्तऋषीनागं सुकृतां यत्र लोकस्तत्रैवं यज्ञं यजमानतिः। ॐ प्रियां को वप्रणतो आपो देवी प्रियं साधन्तरः इदं वदन्तेर्घृतपृष्ठा उदाकुसहस्रपोषं यजमानतिः को वैनक्ति सवङ्क्त्वं शम्भि सन्तान् देवीर्विषः पात्रान् देवज्ये शम्भि सन्तान् देवीर्विषः पात्रं देवज्ये दक्षिणवृतो ब्राह्मणतीर्थेन प्रजापतिम् आवाहयामि ॐ इन्द्रम् आवाहमि ॐ अग्निम् आवाहमि ॐ सोमम् आवाहमि उत्तरप्रणितोदेन आवाहमि ॐ सोमम् आवाहमि ॐ अग्निशोमावाहमि ॐ प्रजापतिमावाहमि ॐ ब्रह्माणमावाहमि ॐ इन्द्रमावाहमि ॐ वसूनामावाहमि ॐ मरुत आवाहमि ॐ रुद्राणामावाहमि अपवस्पर्श ॐ विष्णुमावाहमि ॐ बृहस्पतिमावाहमि ॐ मित्रमावाहमि ॐ वरुणमावाहमि ॐ आदिमावाहमि ॐ आवाहमि ॐ पूषणमावाहमि ॐ कक्षमावाहमि कक्षद्वत सोममावाहमि औपासयज्ञमावाहमि यज्ञदेव विश्वान् देवान् आवाहमि सर्वदेवान् आवाहमि आज्यभागे ॐ प्रजापतिष्ठरूपामि ॐ ब्रह्मणे जुष्टरूपामि ॐ रूपामि ॐ वसुभ्यो रूपामि ॐ मरुद्भ्यो रूपामि ॐ रुद्रेभ्यो रूपामि अपस्पर्श्याम विष्णवे जुष्टरूपामि ॐ बृहस्पते जुष्टरूपामि ॐ मित्राय जुष्टरूपामि ॐ वरुणाय जुष्टरूपामि आदित्येभ्यो जुष्टरूपामि अश्वेभ्यां जुष्टरूपामि पुष्ट्या जुष्टरूपामि ॐ। सोमष्टुपमे औपासर यज्ञाष्टुपमे यज्ञदेवते विश्वेभ्यो देवेभ्यो श्रुतपमे सर्वदेवेभ्यो विश्रमे चरन्तु विश्रमे अग्नेर्ज्योतिषे समितः स्वाहा अमृतस्य वरुणसे अंतर्त्वक्षो अंतर्ताराते स्वाहा प्रत्युटक्ष प्रत्युष्टाराते स्वाहा चिकुरि स्वाहा त्वच्चिद्रन् पवित्रं सूर्यस्त्र विश्व देवस्त्वा पुनः त्वच्चिद्रन् पवित्रं सूर्य देवस्त्वा पुनः त्वच्चिद्रेण पवित्रेण वसो सूर्यस्त्र विश्वः गायत्री समित प्रोक्ष एकविंशति प्रमाणः करण संपूर्ण समित मूलाग्रं स्पर्शयित्वाभ्यर्च अक्षताम् इमाम्य अग्निष्टिका आज्याम् इमाम्य अग्निष्टिका चरुभिः इमाम्य तेन पश्यन्त्वेकच शतं च सहस्रं चायुतं च नियुतं च प्रेतं चार्बुदं च अन्यर्बुदं समुद्रश्च मध्यं चान्तश्च पदार्थश्च इमामे अग्निष्टका तेन पश्यन्तो। ओम इन्द्राय नमः, ओम अग्ने नमः, ओम यमाय नमः, ओम निरुते नमः, ओम वरुणाय नमः, ओम वायवे नमः, ओम कुबेराय नमः, ओम ईशानाय नमः, ओम अग्निये नमः, ओम हुतवहाय नमः, ओम हुताशिने नमः, ओम कुष्ठवर्त्वे नमः, ओम देवमुखाय नमः, ओम सप्तजिह्वाय नमः, ओम वैश्वानराय नमः, ओम जातवेदसे नमः। अदितेन मन्निस्व अनुमतेन मन्निस्व सरस्वतेन मन्निस्व देव सवित प्रसा षष्टि शतसहस्रा अन्यतमक्षमर्भुतमानय अयन्त यद्वा आत्मजातवेदसे नेद्यस्व वर्धस्व चेद्ध चास्वं प्रजा पुष्प ब्रह्मचस्य अन्नाद्य ब्रह्मन् सोमन् यद्वमादशातस्व समेत स्वाहा। वायुद्यादाग्नेयान्तं प्रजापते नैऋत्यादीशानान्तमिन्द्राय स्वाहा। ओम अग्ने स्वाहा, ओम सोमाय स्वाहा, ओम अग्निशोभ्याग्ं स्वाहा, ओम प्रजापते स्वाहा, ओम ब्रह्मणे स्वाहा, ओम इन्द्राय स्वाहा, ओम वसुभ्य स्वाहा, ओम मरुद्भ्य स्वाहा, ओम रुद्रेभ्य स्वाहा। अपवस्पर्श्य ओम विष्णवे स्वाहा, ओम बृहस्पते स्वाहा, ओम मित्राय स्वाहा, ओम वरुणाय स्वाहा, ओम आदित्येभ्य स्वाहा, ओम अश्वेभ्याग्ं स्वाहा, ओम पूष्णे स्वाहा, ओम कक्षाय स्वाहा, ओम कक्षदेवत सोमाय स्वाहा, ओम औपासन यज्ञाय स्वाहा, ओम यज्ञदैवत विश्वेभ्यो देवेभ्य स्वाहा, ओम सर्वदेवेभ्य स्वाहा। दर्वाभिगार्य चरुं सावित्रीं हृत्वा व्यहनुति पुनर्विगार्य ओम भूस्वाहा, ओम भुवस्वाहा, ओम स्वस्वाहा, भूर्भुवस्वस्वादितेन्वमग्गुस्तः अनुमतेन्वमग्गुस्तः सरस्वतेन्वमग्गुस्तः देव सवित प्रासाभिः अस्य देवदेव श्री श्रीनिवास स्वामिनः प्रीत्यर्थं तर्वलोकितात्मकरिष्यमनः वैवाहिक आधारे स्वर मंत्र अक्षर स्रोतश प्राचित्तार्थ वैष्णव होमं होषे। अदितेन मन्निस्व अनुमतेन्व मन्निस्व सरस्वतेन्व मन्निस्व देव सवित प्रसुव। ओम अतो देवावन्तु न यतो विष्णुर्विचक्रमे पृथिव्या सप्तदामपि स्वाहा। इदं विष्णुर्विचक्रमे त्रेधा निददे पदं समूढमस्य पागुं सुरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युज्य सखा स्वाहा। तद्विष्णो परमं पतिं सदा पश्यन्ति सूर्यः दिवेव चक्षुरा तदग्गु स्वाहा। तद्विप्रासो विपण्यवो जागृवागुं सस्यमिन्धते विष्णोर्यत्परं पदग्गु स्वाहा। ओम भूस्वाहा, ओम भुवस्वाहा, ओम सुवस्वाहा, भूर्भुवस्सुवस्वाहा। अदितेन्वमग्गुस्तः अनुमतेन्वमग्गुस्तः सरस्वतेन्वमग्गुस्तः देवसवितप्रासाभिः अग्निप्रतिष्ठापनमुहूर्तस्सु मुहूर्तो महान्तो न गृह्णन्तों सुमुहूर्तोऽस्तु। దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. కన్నుల నిద్దురదేరా గక్కన మేలుకొని ఉన్నతి మొఖాలు చూచేరొకరొకరు. కన్నుల నిద్దురదీరా కన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు. పన్నీరందియరే. నుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. నగవులు నగుకుంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. గగనద్దాలు చూపరి తతితో బాగాలీయరే. గగనద్దాలు చూపరి తతితో బాగాలీయరే. పొగరుదేర కస్తూరి ఉండనీయరే. దేవుడు దేవియునదే తెరదీయరే. పూల పీతాంబరేణోజ్వలం కాంచీదామనిబద్ధ ఖడ్గసహితం కాళాంబుజశ్యామలం లక్ష్మాలంకృతవక్షసం భుజరతచ్చక్రాంబుజం సుందరం పూర్ణేందు ప్రియమానవక్త్రమనిశం శ్రీవెంకటేశం భజే. భృగుమరే చత్రికశ్యప మహర్షి మధ్యే స్థిత్వాశనే కుశమయే సముదీరయంతం శ్రీశాస్త్రసారమఖిలం విఖనో మునీంద్రం భూయో నమామి భువనేక గురుం ప్రసన్నం. అత భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్య పరిమితశక్త్యా భ్రియమాణస్య మహాజలౌఘస్య మధ్యే పరిభ్రమణమానానాం అనేకకోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యాపః తేజో వాయు ఆకాశహంకార మహత్ అవ్యక్తాఖ్యా సప్తావరణైరావృతే అస్మిన్ మహతి బ్రహ్మాండమండలే ఆధారే శ్రీవరాహ కూర్మ అష్టోపరి ప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అతో భాగే మహానాలాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫణా మణిమండలమండితే ఐరావత పుండరీక వామన కుముద అంజన పుష్పదంత సార్వభౌమ సుప్రతీకాఖ్య అష్టదిగ్దంతి శుండా తండోతంబితే అమరావతి తేజోవతి సంయమని రక్షోవతి సింధుమతి గంధవతి అలకావతి యశోవతి ఇది అష్టదేవపురీ విరాజితే ఇంద్రాగ్నియమ నిరితి వరుణ వాయు కుబేర ఈశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకాలోకాచల వలయతే లవణ ఇక్షు సురా సర్పి దధి క్షీరా శుద్ధోదకాఖ్య సప్తార్ణవ పరివృతే జంభూ ప్లక్ష కుశక్రౌంచ శాక శాల్మలి పుష్కరాఖ్య సప్తద్వీపే ద్వీపితే మాహేంద్రమల సుక్తిమదృక్షపతి యాత్ర సప్తకుల విరాజితే భారత కిం పురుష హారేలా అశ్వకేతకమాలా హిరణ్యకరమణక కురు వర్షాఖ్య నవ మధ్యే వర్షే ఇంద్రకశేరుతామ్ర గభస్తి పున్నాగ గంధరసోభ్యవర్ణ భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మహాసరోరుహాకార 50 కోటి యోజన విస్తీర్ణ లక్ష యోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే క్షేత్రే కర్మ భూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్య రేఖాయాः పూర్వదిగ్భాగే మేరోः దక్షిణదిగ్భాగే శ్రీకృష్ణా గౌతమ కావేర్యాణాం మధ్యప్రేసే ఆదివరః క్షేత్రే శ్రీవెంకటాచలే స్వామి పుష్కరిణీ తీరే శ్రీ శ్రీనివాస స్వామి భగవదాలే సమస్త భగవత్ భాగవత ఆచార్య సన్నిధో సకల జగత్స్రష్టుః పరార్ధద్వయ జీవినో బ్రహ్మణో ద్వితీయ పరార్ధే ప్రథమ వర్షే ప్రథమ పక్షే ప్రథమేహని ద్వితీయ యామి త్రయోదశ ఘటికా 42 ఘటికాసు గతాసు తృతీయ ముహూర్తే ప్రథమ ప్రాణాయామకాలే పురుహూత నామధేయ ఇంద్ర సమయే పార్థివ ప్రళయ కూర్మ అనంత శ్వేతవరః బ్రహ్మ సావిత్రాఖ్యా సప్తకల్పానాం మధ్యే పంచమే శ్వేతవరః కల్పే స్వాయంభువ స్వారోచిత ఉత్తమ తామస రైవత చాక్షుషవైవ సూర్యసావరణి ధర్మణి దక్షిణి రుద్రసావరణి బ్రహ్మసావరణి ఇంద్రసావరణి వేదసావర్ణాఖ్య చతుర్మన్వంతరాధ్యే సప్తమే వైవస్వతమన్వంతరే తత్ర 71 మహాయుగానాం 27 మహాయుగేష్వ అతీతేషు తదుపరి 28 మహాయుగే. अष्टाविंशति सहस्रान्वित सप्तदश लक्षाब्दे कृतयुगे याते षण्णवति सहस्रान्वित द्वादश लक्षाब्दे त्रेतायुगे याते चतुष्षष्टि सहस्रान्वित अष्टलक्षाब्दे द्वापरयुगे याते द्वात्रिंशदान्वित लक्षाब्दे वर्तमाने कलिगे प्रथमपादे युधिष्ठिर विक्रमार्क शालिवाहन विजय अभिनन्दनागार्जुन कल्कि भूपाख्य मध्ये तृतीये शालिवाहन सखे अस्मिन् देशे शुभमुहूर्ते एकजन्म इह जन्म चेतक्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहस्याशे च वृत्त अनावृत्त महापातकादि समस्त दुरितक्षयार्थं दश पूर्वेषां दश अपरेषां मद्वंश्यानां मातृवंश्यानां सर्वेषां पितॄणां कुम्भीपाकलोहित आधाम तपसङ्घात कालसूत्रातिविविधेभ्यो महाघोरेभ्यो नरकेभ्य उत्तीर्य तिले सूर्यमण्डलपर्यन्तं कुटराशेर्वर्षसहस्रावसाने एकैक तिल अपकर्षणक्रमण सर्वराशि अपकर्षण संमितकाले श्रीमहाविष्णुलोके निवाससिद्ध्यर्थम् आदित्यलोके ब्रह्मलोके ध्रुवलोके गोलोके निवाससिद्ध्यर्थं त्रिगुणीकृत अग्निष्टोम अतिरात्र अप्त्योर्यम सान्तपन वाजपेय पौण्डरीक अश्वमेधादिशतक्रतु पुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्यमिति चतुर्विध मोक्षफलसिद्ध्यर्थं लक्ष्मीनारायण प्रीत्यर्थं परत्व विभव व्यूह अंतर्यामि अर्चा स्वरूप रूप गुण विभवैश्वर्यादि निरूप्य श्री विखनो मुनीन्द्र मतानुसारिभिः भृग्वादिभिः मन्वादिभिः वसिष्ठादिभिः दिव्य महर्षिर्युक्त गुरुह्य धर्मशास्त्र पुराण इतिहास प्रतिपादित कन्यादान कल्पोक्त संपूर्ण सकल फलावाप्त्यर्थं षोडश महादानेषु मुख्यभूतं सालङ्कृत कन्यका महादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटि ब्रह्माण्ड नायकस्य अनंत कल्याण गुणगण गांभीरस्य दिव्यमंगल विग्रहस्य सुदर्शन पाञ्चजन्य शार्क कौमोदकी नन्दकादि दिव्य पञ्चायुधधर विराजितस्य पद्माङ्कित कोटि सूर्य प्रकाशितस्य श्रीमदो वैकुण्ठनायकस्य श्रीमद्वैखानसागमोक्त भगवच्छास्त्रोक्त मार्गेण आङ्गिरस बार्हस्पत्य भारद्वज त्र्यारुषेय प्रवरान्वित भारद्वज गोत्रोद्भवस्य पञ्चविध व्यूह विभेदेन प्रवर्तमानस्य परत्व विभव व्यूह अन्तर्यामि अर्चावतार रूपस्य भगवतः परवासुदेवस्य महाविष्णोः परब्रह्मणो न प्रेम आङ्गिरस बार्हस्पत्य भारद्वज त्र्यारुषेय प्रवरान्वित भारद्वज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति सुखीयमानस्य त्रिगुणात्मिकस्य गुणत्रयकर्मणो विधिवशात् उत्पत्ति स्थितिलयकार प्रवर्तमानस्य महाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गिरस बार्हस्पत्य भारद्वज त्र्यारुषेय परवरान्वित भारद्वजस गोत्रोद्भवस्य देवता निकुट मकुट मणिगण विजृंभित पादारविन्दस्य अर्चावतार रूप भगवता प्रद्युम्नावतारस्य महाविष्णोः आदिनारायण शर्मणः पुत्राय आङ्गिरस बार्हस्पत्य भारद्वज त्र्यारुषेय प्रवरान्वित भारद्वजस गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यमाल्याशोभिताय दिव्यपीताम्बरधराय दिव्यावताराय प्रसन्नपारिजाताय स्वर्णगरुडवाहनारूढाय अचिन्त्यात्मिक नित्ययौवन स्वभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो अखिल लोक पवित्राय श्रवणनक्षत्रे मकर रासो जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय। ऋग्यजुस्साम अथर्वण सकल वेदाध्यायिनीं भार्गवचवणाप्नुवानौर्ववैदल पञ्चारुषेय प्रवरान्वित भार्गवत्रोत्तीं सर्वालङ्कारवतीं प्रातुलां सुराङ्गना संसेवित पादारविन्दां महाविष्णोः वक्षस्थल निवासिनीम् आनन्दगुणात्मिकां मूर्तिरूपा। उत्तर पलुगुनी नक्षत्रे कन्या राशो जातां भृगो संकल्पतनयां भार्गवीं श्रीदेवी नाम्नीं इमां कन्यां वृणीमहे वृणीध्वं दास्यामि। ऋग्यजुस्साम अथर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणे द्रवत्र्यार्षेय प्रवरान्वित काश्यपश गोत्रोद्भवीं सर्वालङ्कारवतीं प्रातुरां सुराङ्गना संसेवित पादारविन्दां महाविष्णोः अत्यन्त मनोहरीम् अत्यन्त सौन्दर्यवतीं बहुश्यामलाङ्गीं विष्णोः पुराणमहिषीं प्रकृति अंश सम्भूतां रेवती नक्षत्रे मीनरासो जातां कश्यप प्रजापति संकल्पतर्यां काश्यपीं भूदेवी नाम्नीं मां कन्यां वृणीमहे वृणीध्वं दास्यामि। कन्यां कनकसम्पन्नां कनकाभरणेरुतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकचिकीर्षां कन्यां साध्वीं सुशीलय सुमितसे प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्या सर्वदेवताः मां कन्यां प्रदास्यां प्रीणातु कमलापतिः। कन्यादानमुहूर्तः सुमुहूर्तो महान्तो निगृह्णन्तुं सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु तथास्तु। ओम नमो वेंकटेशाय। भगवान श्री वेंकटेश्वर स्वामी के इस कल्याणोत्सव में, इस परिणयोत्सव में, इस विवाह उत्सव में कन्यादान का पवित्र कार्य संपन्न हुआ। माताओं का कन्यादान ताल्लपाका अन्नमाचार्य महाराज के वंशज ही आज भी करते हैं, क्योंकि तालपाका अन्नमाचार्य महाराज ने ही इस पवित्र कल्याणोत्सव का शुभारंभ किया था 15वीं शताब्दी में। लगभग 600 वर्ष होने को आए। अब भी यह कल्याणोत्सव अबाध गति से, वैभवपूर्ण रीति से संपन्न किया जा रहा है। यह ईश्वर भगवान श्री वेंकटेश्वर स्वामी बालाजी की कृपा ही है। श्री ताल्लपाका अन्नमाचार्य महाराज के वंशज ही आज भी कन्यादान कर रहे हैं। उन पर भगवान की असीम कृपा है। उनके पूरे वंश को उन्होंने यह वरदान दे दिया है। यह पवित्र कल्याणोत्सव आनंद निलयम में संपन्न किया जा रहा है, जो कि तिरुमला के पावन पर्वत पर है। यहाँ भगवान श्री वेंकटेश्वर स्वामी के दर्शन करने करोड़ों व्यक्ति आते हैं। प्रतिदिन लगभग 1 लाख व्यक्ति यहाँ पर दर्शनों हेतु आते हैं। अब मंगल सूत्रों का प्रक्षालन किया जा रहा है। इन मंगल सूत्रों का यथाविधि पूजन करके, भगवान का आशीर्वाद लेकर के माताओं को ये मंगल्य धारण करवाया जाएगा, जो कि वैदिक विवाह की एक अत्यंत महत्वपूर्ण प्रक्रिया है, अनिवार्य प्रक्रिया है। दोनों माताएं वधुओं के रूप में, जगन माताएं, भगवान श्री वेंकटेश्वर स्वामी की दोनों उभय देवियां, माता श्रीदेवी एवं माता भूदेवी। प्रतिदिन हम लोक कल्याण के लिए, लोक क्षेमार्थ यह पवित्र कल्याणोत्सव संपन्न करवाते हैं अर्चक स्वामियों के माध्यम से। इस कल्याणोत्सव का उद्देश्य ही है कि संसार का कल्याण हो, भगवान की कृपा दृष्टि हम सब पर बनी रहे। भगवान के इस परम पवित्र कल्याणोत्सव की बहुत ही अत्यधिक महिमा बताई गई है। इसके दर्शन से हमारी 21 पीढ़ियों का कल्याण हो जाता है। लेकिन भक्ति, श्रद्धा, आस्था, विश्वास के साथ हमें इसका दर्शन करना चाहिए। आनंद निलयम आनंद ही आनंद प्रसारित करता है। भगवान की कृपा से भगवान का यह प्रसिद्ध आलय हम सबको आनंद प्रदान करता है। यहाँ आनंद ही आनंद है। इस आनंद निलयम का जो प्रवेश द्वार है, उसे महाद्वारम कहा जाता है। करोड़ों जन्मों के पुण्य फलों के कारण पृथ्वी पर प्रकटित वैकुंठ का यह प्रवेश द्वार है। जो प्रथम प्रवेश होता है वह महाद्वार है। कलयुग के प्रत्यक्ष देव श्री वेंकटेश्वर स्वामी जी के प्रधान आलय का प्रवेश द्वार महाद्वार, इसे पड़ी कावली, सिंह द्वार, मुख द्वार भी कहा जाता है। नित्य कल्याणम यानी नित्य परिणय के हर तोरण द्वार, हर आम के पत्तों के तोरण से ऊंचे केलों के स्तंभ में यह महाद्वार ఓం నిత్య అత మాంగళ్య ధారణ సుముహూర్త కాల. ఓం ప్రజాపతి సోమగం రాజా నమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అతః సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతునా కంఠే బధ్నామి సుభగే రక్షధ్వం భువనత్రయం శ్రీదేవ్యై నమః మాంగళ్య కరోమి. ఓం ప్రజాపతి సోమగుం రాజా నమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అతః సీతా సావిత్రీ మాంగళ్యం తంతునానేన జీవరక్షక హేతునా కంఠే భద్రామి సుభగే రక్షధ్వం భువనత్రయం. మహేదేవ్యై నమః మాంగళ్య ధారణం కరోమి. మాంగళ్య ధారణ ముహూర్త సుముహూర్తో మహా గృహ్ణంతుం సుముహూర్తోస్తుం సుప్రతిష్ఠితం అస్తుం తథాస్తు. గోవింద హరి గోవింద. దేవుడొక్కడే మాకు దిక్కుగాని, దేవుడొక్కడే మాకు దిక్కుగాని, కావనెవ్వరును లేరు కతలింతే కాని. దేవుడొక్కడే మాకు దిక్కుగాని, కావనెవ్వరును లేరు కతలింతే కాని. దేవుడొక్కడే మాకు దిక్కుగాని, దిక్కుగాని. గోవింద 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 గోవింద. పచ్చి ఒళ్ళు మోచితిమి, పాపమెల్లా చేసితిమి, హెచ్చిన మీదటి సుద్దులు ఏటివో కాని. పచ్చి ఒళ్ళు మోచితిమి, పాపమెల్లా చేసితిమి, హెచ్చిన మీదటి సుద్దులు ఏటివో కాని. రచనబడే మా గుట్టు రమణుల చేత. గోవింద గోవింద గోవింద. రచనబడే మా గుట్టు రమణుల చేతబెట్టు, అచ్చమై ఇందుకు పరిహరమేదు కాని. దేవుడొక్కడే మాకు దిక్కుగాని, కావనెవ్వరును లేరు కథలింతే కాని. దేవుడొక్కడే మాకు దిక్కుగాని, దిక్కుగాని. గాలిముట చిక్కితిమి, కన్న చోటే తొక్కితిమి, ఆలించి ఏమిటి వారమై మోకాని. గాలిముట జిక్కి మీ కన్న చోటే తొక్కితిమి ఆలించి ఏమిటి వారమయ్యేమో. లాజహోమ హోషే అదితేన మన్నిస్వ అనుమతేన్వ మన్నిస్వ సరస్వతేన్వ మన్నిస్వ దేవ సవిత ప్రసవ ఇమాం లాజానమభిగార్య. ॐ इमान् लाजानापपामि समृद्धिकरणान् मम तुभ्यं च संवरणान् तदग्निरनुमन्यताम् यं नार्पभ्रूतेऽग्नो लाजानावपन्ते दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननात् तदग्निरनुमन्यताम् यं नार्पब्रूतेऽग्नो लाजानावपन्ते दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। ॐ इमान् लाजापामि समृद्धिकरणान् मम तुभ्यं च संवननास्तदग्निरनुमन्यतां यं नार्पब्रूतेऽग्नो लाजानावपन्ते दीर्घायुरस्तु मे पतिरेदन्तां ज्ञातयो मम स्वाहा। ॐ भूस्वः ॐ भुवस्वः ॐ स्वस्वां भूद्भुवस्वस्वः मम गुस्तः नतिं मम गुस्तः सरस्वतीं मम गुस्तः देव सत्प्रासाभिः देवदेवस्य श्री श्रीनिवासस्वामिनः प्रीत्यर्थं सर्वलोकहितार्थं करिष्यमाणः वैवाहिमोत्सकरं सर्वदोषप्राचित्तार्थं वैष्णवं होषे अतिथेर्मन्यस्व अनुमतेन्व मन्यस्व सरस्वतीन्व मन्यस्व देव सवितप्रस्व ॐ अतो देवावन्तो यतो विष्णुर्विचक्रमे पृथिव्या सप्तदा भवि स्वाहा। इदं विष्णुर्विचक्रमे त्रेधा निदते पदं सपुडमस्य पागुं सुरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोप अदाभ्या ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पश्यत यतो व्रतानि पस्पसे इन्द्रस्य युज्य सखा स्वाहा। तद्विष्णो परमं पदं सदा पश्यन्ति शूरयः दिवेव चक्षुरतद्गुस्वाहा। तद्विप्रासो विपण्यवो जागृभागं सस्यमिन्धते विष्णोर्यत्परमपदगुस्वाहा। ॐ भूस्वाहा ॐ भुवस्वाहा ॐ सुवस्वाहा भूर्भुवस्वस्वाहा। अदितेन् मम गुस्तः अन्वितेन् मम गुस्तः सरस्वतेन मम गुस्तः दप्रासाभि देवदेवस्य श्रीनिवासस्वामिनः प्रीत्यर्थं सर्वलोकहितार्थं करिष्यमाणः वैवाहिकमत्स्यकर्मणि कर्म साद्गुण्यार्थम् उपरिष्ट अन्तहोमं होषे अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवित प्रसव एतस्य कर्मत्यरेचं यद्वाण्यमहम् अग्निषत्विष्टकृति विद्वान् सर्वज्ञं स्विष्टगुं सहुतं करोति मे स्वाहा। अग्ने स्विष्टकृत हुताहुतीनं कामानगं समद्धयित्रे स्वाहा। अग्नये स्वाहा। अग्नेयेन्नादाय स्वाहा। अग्नेन्नपते स्वाहा। प्रजापते स्वाहा। इन्द्राय स्वाहा। विश्वेभ्यो देवेभ्य स्वाहा। सर्वाभ्यो देवताभ्य स्वाहा। सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं दैवतमुष्मे स्वाहा। अग्नये स्विष्टकृते स्वाहा। वास्तुपते नमो वास्तुपते स्वाहा। यन्मात्रोमिन्दाबुदग्नि तत्पुनरः जाते वेद विचर्षण स्वाहा। पुनरग्नि चक्ष पुनरिन्द्रो बृहस्पति एदोस्ते दिशि स्वाहा। समिदसि तेजोसि तेजोमयि देहि स्वाहा। यमस्य धीमहि मृत्युर्मे पाहि स्वाहा। सूर्यस्य धीमहि चक्षुर्मे पाहि स्वाहा। सोमस्य धीमहि चित्तं मे पाहि स्वाहा। वायोर्धीमहि प्राणान् मे पाहि स्वाहा। ब्रह्मणो धीमहि बुद्धिं मे पाहि स्वाहा। अग्निर्भुक्तगुस्वाहा वेदर्भुक्तगुस्वाहा द्योर्भुक्तगुस्वाहा पृथिवीभुक्तस्वाहा ओषधि वनस्पति गन्धर्व रहस्य भुक्तगुस्वाहा अग्निर्जीर्णगुस्वाहा वेदिर्जीर्णगुस्वाहा द्योर्जीर्णगुस्वाहा पृथिवीजीर्णगुस्वाहा ओषधि वनस्पति गन्धर्व रहस्यव जीर्णगुस्वाहा। अथ पूर्णाहुतिकालमुहूर्तः। ॐ सप्तते अग्नि समेत सप्त जिह्वा सप्त ऋषिः सप्तधाम प्रियाणि सप्त होत्र सप्त धात्वजन्ति सप्त योनिरापृषस्व घृतेन स्वाहा। घृतदान विद्वान् अष्टघृतेन पूर्णमाहुतिं जुहोमि स्वाहा। समिन्द्रे विश्वेऽपि देवी प्रन्तं दिव्यमनवो गच्छतो यत् स्वाहा। आजेशम् इन्द्राय जुहोमि स्वाहा। पूर्णादिकालमुहूर्त सुमुहूर्तो महान्तो न गृह्णन्तु। ॐ स्तृपितो वेदिस्तृपितो द्योस्तृपितो पृथिवीस्तृपितो ब्रह्माद्यस्तृप्यन्तमोषधि परस्परि आत्रत्य तृप्यन्ताम् अतिर्मम गुस्तान् गुस्तरतिर्मम देवस्य प्रासाभिः पवित्रस्य पवित्रमे भूयस्व पूर्णमस्य पूर्णं मे भूयस्व सत् सर्मे भूय सर्वं सर्वं मे भूयस्व अक्षितमक्षेत्यजो अक्षितमस्य मामे चेष्टाः प्राच्यां दक्षिणायां प्रतीच्याम् उदीच्याम् ऊर्ध्वायम् अतोदरदः आपोष्टामयोपः पश्चिमतः पश्चिमतो विष्णो सदमति दक्षिणतो विष्णो सदति उत्तरतो विष्णो सदति प्राच्यां विष्णो सतमसि। सर्वाङ्कुचाङ्करन्ति विसृज्य अपवस्पर्श्याब्धि प्रोक्ष्य आप्यायन्तामिति जुहोति. ఓం ఓం ఆప్యాయంతామాపవోషధయో మరుతాం పృషతయస్తది వంగచ్చ తతో న వృష్టిమేరే స్వాహ. శుద్ధ్యంతాం దేవసదనగం శుద్ధ్యంతాం దేవసదనం. ఓం త్రయాశం జమదగ్ని తస్య పశ్య త్రయాశం యద్దేవానాం త్రయాశం తన్మే అస్తు త్రయాశం. ఆపుష్టాం యో భవః త్రయాశం జమదగ్నే కస్య పశ్య త్రయాశం యద్దేవానాం త్రయాశం తన్మస్తు త్రయాశం. ఓం దీర్ఘాయిత్వాయ బలాయ శతాయ శతం చ వర్చసే త్రయాశం. ఆపోష్టాత్మం ప్రోక్ష ఆపోష్టమయోపః ఓంచ మే స్వరచ్చ మే యజ్ఞోపచతే నమచ్ఛాయత్తేను తస్మైతే బాలకృతం వా చరితం వా సత్యహీనం వా పుష్పహీనం వా హోత్రహీనం వా వశరద్హార ఉపాగ్నే జాతవిస భగవాన్ పరజ్వ నమః. శ్రీమన్నారాయణార్పితమస్తు. బ్రహ్మణే సోమన్ పునఃపాద్యాచమనీయం సోర్ప్యామి. బ్రహ్మణ సోమన యదాస్థలం యదాస్కం ప్రవేశయామి. యజ్ఞేశ్వరాయ నమః. గుడోపహరం సమర్పయామి. ఆద్యశేషం సమర్పయామి. నమస్తే గార్హపత్యాయ నమస్తే దక్షిణాగ్నే నమ ఆహవనీయాయ మహావేద్య నమో నమః. కాండద్వయోపపాద్య కర్మ బ్రహ్మ స్వరూపిణే స్వర్గాపవర్గ రూపాయ యజ్ఞేశ నమః. యజ్ఞేశాచ్యుత గోవింద మాధవానంద కేశవ విష్ణు ఋషికేశ వాసుదేవ నమోస్తే. యజ్ఞేశ్వరణ యథాస్థానం ప్రవేశయామి. సర్వం శ్రీమన్నారాయణార్పణమస్తు. కాయేన వచా మనస ఇంద్రియం వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్య సకలం పరస్మై శ్రీమన్నారాయణ సమర్పయామి. ఓం యన్మంత్రహీనం తదహీనం భవతు తదృషీణాం తపసా పృథివ్యా క్షమయా దేవామనయో మామాభిషంతాం శాస్త్రామే వాచ సంవిశంతం తదస్మాకం భూతే రైమత్యే పుష్టిమత్యే మనోనుభవతు వర్చో భవతు సర్వమస్మాకం సంపదస్తు. స్వస్తి శ్రద్ధా మేధాం యశః ప్రజ్ఞా విద్యా బుద్ధిం శ్రియం బలం ఆయుష్యం తేజ ఆరోగ్యం దేహి హవ్యవాహనాం యస్య స్మృత్యా చ నామోక్త్వా తపోహోమ క్రియాదిశో న్యూనం సంపూర్తాం యతి సద్యో వంతే హుతాసా మంత్రహీనం క్రియాహీనం భక్తిహీనం హుతాసాం యద్దుతం తం మయా దేవా పరిపూర్ణం తస్తే ప్రమాదాత్ కురుతాం కర్మ పృచ్ఛవేతాధ్వర్యతి స్మరణాద్యవ తద్విష్ణోః సంపూర్ణం స్యాతితి స్మృతిః. ఓం సర్వం శ్రీ భూనీలా సమేత శ్రీ శ్రీనివాసార్పితమస్తు. ఓం సర్వా శ్రీ భూనీలా समेत श्रीनिवास अर्पणमस्तु। पूर्णाहुति संपन्न हुई भगवान के पवित्रतम विवाह होम की। सभी आह्वान किए गए देवताओं को उनके उनके हविष्य प्रदान करके ससम्मान विदा किया गया है। अब वारणमायरम का यह कार्यक्रम चल रहा है। इसमें वर के तरफ से अर्चक स्वामी एवं वधुओं के तरफ से अन्नमैया महाराज के वंशज इस वारणमायरम को संपन्न कर रहे हैं। भगवान के विवाह के इस पवन पवित्र अवसर पर यह वारणमायरम संपन्न किया गया। अब भगवान के गले में पहनी हुई पुष्पमाला को दोनों वधुओं को बारी बारी से पहनाया जाएगा। यह विवाह के संपन्नता का प्रतीक है। ये देखिए, इस परम पवित्र वरमाला पुष्पमाला के दर्शन कीजिए। माता श्रीदेवी के गले में पहनाया गया भगवान का यह पुष्पमाला। प्रथम वधु मातेश्वरी श्रीदेवी उत्तर फाल्गुन नक्षत्र के कन्या राशि में प्रकटित भार्गव गोत्र की माता है। ये भरद्वाज गोत्र श्रवण नक्षत्र मकर राशि में प्रकटित भगवान श्री वेंकटेश्वर बालाजी। अब द्वितीय वधु हैं कश्यप गोत्र की माता, रेवती नक्षत्र में मीन लग्न में प्रकटित माता भूदेवी। उन्हें भी यह पुष्प पहनाए प्रणाम किया गया। भगवान को पुनः पुष्पमाला पहना दी गई है। अब दोनों माताओं को भगवान के अगल बगल स्थित किया जाएगा। ये देखिए, भक्तों के मुखों पर हम श्रद्धा, आस्था, भक्ति, निष्ठा, प्रेम के भाव हम देख रहे हैं। वे अभिभूत हैं इस पवित्रतम कल्याणोत्सव के में उपस्थित होकर। ये वे भाग्यशाली भक्त हैं जो कल्याण वेदिका के समक्ष बैठ कर के अपने भाग्य को सराह रहे हैं और अभिभूत होकर के वे इस पवित्र कल्याण में सहभागी बने हैं। हम सब भी पुण्यात्मा हैं। हम सब के भी करोड़ों जन्मों के पुण्य ही हैं जो हमें इस पवित्र कल्याणोत्सव में साक्षी बनने का अवसर प्रदान कर रहे हैं। हमारे करोड़ों जन्मों के पुण्यों का फल है, अन्यथा कोई ऐसे पाता इस पवित्र कल्याणोत्सव को। दर्शन कीजिए भगवान का, दोनों माताओं के साथ दर्शन। विवाह उपरांत प्रतिदिन 12 बजे दोपहर को यह कल्याणोत्सव संपन्न किया जाता है। इसका दर्शन करें, इस दुर्लभ दर्शन का लाभ उठाएं, भगवान के चरणों में प्रणाम करें। నవ్వినే పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. ఊరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి. विना वेङ्कटेशं ननाथो ननाथः, सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।